अखण्डमण्डलाकारं व्याप्तमेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। समुपस्थितान् संस्कृतप्रेमिणः तथा सुमधुरतया आलापकान् एवं आयोजकान् इतरान् ये शुश्रूषुंश्च प्रणम्य चवेतु हि इति फेस्बुक् पुटस्य पक्षतः आयोज्यमानस्य संस्कृतसप्ताहोत्सवस्य प्रक्रमे अस्मिन् अद्य सुभाषितानाम् अथवा श्लोकानाम् आलापनात्मके भूषणम् इत्याख्ये कार्यक्रमे अस्मिन् भवतां सर्वेषां स्वागतम्। तत्र अस्माभिः साकम् अधुना श्रूयते? आम्, अस्माभिः साकम् अधुना त्रयः श्लोक आलापकाः समवेताः वर्तन्ते। इतोपि द्वौ कदाचित् नाम तेषां कार्यान्तरवशात् ते अधुना न समायातौ तौ, तथापि शीघ्रमेव कदाचित् ते समायास्यतः इति विश्वासः। कार्यक्रमे अस्मिन् अहम् आदौ एतान् परिचाययितुम् ईहे। तत्र आदौ हितेशभट्टः, अयं महोदयः अत्र कर्णाटकराज्यतः समागतः वर्तते। महोदयः शृङ्गेरीस्थे राजीव गान्धी परिसरे न्यायशास्त्रम् अधीयानः वर्तते। एवं महान् नैयायिकः नाम नैयायिकस्य अस्य महोदयस्य कार्यक्रमे अस्मिन् समुपस्थितिः अस्माकम् वर्धिका वर्तते इत्यतः तेषां कृते स्वागतं व्याहरामि। एवं ततः परं वर्तते अत्र राजस्थानराज्यतः अत्र समायातः वर्तते अंतरिक्ष अगरवालः। अयं महोदयः वैयाकरणः वर्तते, जयपुरपरिसरे व्याकरणम् अधीते एवं अखिलभारतीयशास्त्रीयस्पर्धासु शलाकपरीक्षायां लब्धस्वर्णपदकः वर्तते इति नाम अस्य विषये विशेषतया वक्तव्यं वर्तते। तथा तबलावादनमपि सम्यक् जानाति। इतोपि सङ्गीतक्षेत्रे बहु किमपि एतैः ज्ञायते, क्रियते च। तत्र नाम एतेषां सम्यक् नाम प्रसिद्धिः वर्तते। मम मित्रकल्प एवम् अस्य महोदयस्य कृतेपि स्वागतं व्याहरामि। तथा अत्र तृतीया या वर्तते चिन्मया इनामदार, सा पुणे नगरात् अत्र समायाता वर्तते। इयं संस्कृतछात्रा न वर्तते, तथापि संस्कृतक्षेत्रे नाम संस्कृतज्ञेषु अस्याः लोकप्रियत्वं नूनं वर्तते। यतोहि अखिलभारतीयशास्त्रीयस्पर्धासु काव्यकण्ठपाठादि प्रतियोगितासु अस्याः प्रतिभागित्वं तथा रजतपदकादिकम् अनया प्राप्तं च तत्र। अतः एवञ्च अधुना आधुनिक आयुर्विज्ञानस्य छात्रा वर्तते। अस्यै अपि सप्रणति स्वागतं व्याहरामि। तथा इतोपि आलापकौ द्वौ कदाचित् अग्रे आगच्छेयाता, पश्यामः। साक्षात् कार्यक्रमस्य आरम्भम् ईहे, अतः तदर्थम् अहं हितेशभट्टमहोदयम् अनुरुन्धे यत् ते स्वश्लोकानां वाचनेन अस्मान् तोषयन्तु। हितेशभट्टमहोदय, आरम्भं करोमि। आम्। पृथिव्यां त्रीणि रत्नानि जलमन्नं सुभाषितं, मूढैः पाषाणखण्डेषु रत्नसंज्ञा विधीयते। पृथिव्यां प्रधानतया त्रीणि एव रत्नानि भवन्ति, तानि च जलम् अन्नं सुभाषितम् इति। भूमौ विद्यमानानां प्राणिनां पक्षिणां सस्यानां कृते जीवनाय जलमन्नम् अत्यावश्यकम् एव। तृतीयं रत्नं भवति सुभाषितं। सुभाषितं तु कर्तव्याकर्तव्यं बोधयति, किन्तु मूढाः सामान्यमाणिक्यवैडूर्यादि पाषाणादिरत्नेनैव रत्नमिति मनसि निधाय जीवनं यापयन्ति इति अस्य आशयः। एवं
एकेनापि सुवृक्षेण पुष्पितेन सुगन्धिना वासितं तद्वनं सर्वं सुपुत्रेण कुलं यथा। वने बहवः वृक्षाः भवन्ति, किन्तु सर्वेषु वृक्षेषु पुष्पं न विकसति। किन्तु एकस्मिन् सुवृक्षे पुष्पं विकसितं चेत् सम्पूर्णं वनं सुगन्धयुक्तं भवति। तथा एकेन सुपुत्रेण तस्य कुलमेव श्रेष्ठं भवति। अतः सर्वैः सज्जनैः भाव्यं, सुपुत्रैः भाव्यम् इत्याशयः। यद्धात्रा निजभालपट्टलिखितं स्तोकं महद्वाधनं तत्प्राप्नोति मरुस्थलेऽपि नितरां मेरौ ततो नाधिकम्। तद्धीरो भववित्तवत्कृपणां वृत्तिं वृथा मा कृथाः कूपे पश्य पयोनिधावपि घटो गृह्णात् तुल्यं जलम्। विधिना सर्वेषां ललाटपटले यद्यद् लिखितं सः तदेव प्राप्नोति। सः मरुस्थले भवति चेदपि तत् प्राप्नोति एव, सः मेरौ भवति चेदपि तत् प्राप्नोति एव, ततः अधिकं तु न प्राप्नोति। अतः तस्मात् भवन्तः धीराः भवन्तु। वित्तवतां पुरतः गत्वा याचनां मा कुर्वन्तु, यतोहि कूपो वा भवतु समुद्रो वा भवतु घटः स्वशक्त्यनुरूपमेव तुल्यमेव जलं गृह्णाति इति। असुरसुरनराणां यो न भोगेषु तृप्तः कथमपि मनुजानां तस्य भोगेषु तृप्तिः। जलनिधि जलपाने यो न जातो वितृष्णः तृणशिखरगताम्भः पानतः किं स तृप्येत इति। यः जनः संसारे भ्रमन् सुरादीनां भोगैरपि तृप्तो नाभूत् सः नराणां भोगैः तृप्तः कथं स्यात्। यः समुद्रं पीत्वापि विगततृष्णः नाभूत् सः तृणाग्रे विद्यमानेन जलबिन्दुना कथं तृष्णारहितः भवितुं शक्नोति। मातेव रक्षति पितेव हिते नियुङ्क्ते कान्तेव चापि रमयति अथापनीयखेदम्। लक्ष्मीं तनोति वितनोति च दिक्षु कीर्तिं किं किं न साधयति कल्परतेव विद्या। मातेव विद्या संरक्षति, पितेव विद्या हिते नियोजयति, पत्नीव विद्या खेदमपहृत्य रमयति। विद्या लक्ष्मीं तनोति, विद्या दिक्षु कीर्तिं च वितनोति। इयं विद्या किं किं न साधयति, इयं विद्या कल्पवृक्ष इव अस्ति। धन्यवादः। अस्माकम् अद्य सुभाषितानाम् आलापनात्मकः अयं कार्यक्रमः। तत्र आदौ एव एतैः सुभाषितस्य रत्नत्वं कथं वर्तते इति तस्य माहात्म्यम् अस्माकं कृते एतैः बोधितं। तेनैव आरम्भः कृतः इति मम महतः हर्षस्य विषयः। एवं बहु सुष्ठुरूपेण एतैः श्लोकवाचनं तथा श्लोकस्य संस्कृतेन एव प्रतिपादनमपि कृतम् इति कृत्वा एतेषां कृते साधुवादाः। एवं क्रमेऽस्मिन् अहम् अन्तरीक्ष अगर्वाल महोदयम् अनुरुन्धे यत् तेपि सुभाषितपाठेन नाम पाठनमाधुर्येण अस्मान् तोषयन्तु। नमः सर्वेभ्यो। श्रूयते ध्वनिः? आम्, श्रूयते। अहम् अद्य कानिचन पद्यानि सार्थं प्रस्तौमि। उपायमास्थितस्यापि नश्यन्त्यर्थाः प्रमाद्यतः हन्ति नोपशयस्थोऽपि शयालुर्मृगयुर्मृगान्। अर्थात् उपायेन साधनेन वा कार्यं कुर्वाणः कश्चित् जनाः यदि प्रमादी भवति चेत् तस्य अर्थाः न कदापि सिद्ध्यन्ति, तस्य प्रयोजनानि सदैव विफलतां प्रयान्ति। यथा हि अत्रैव अर्थान्तरं न्यस्यते। यथा कश्चित् व्याधः उपशयस्थः, उपशयो नाम मृगमार्गस्थाने आत्मगुप्तिस्थानं गर्तविशेषः। तत्रस्थोऽपि व्याधः मृगान् हन्तुं नैव समर्थः यदि सः अतीव निद्रालुः भवति। निद्राग्रस्तः व्याधः मृगान् नैव हनिष्यति इति। अतः नरेण तत्परेण भाव्यम्। मृद्घटवत् सुखभेद्यो दुस्सन्धानश्च दुर्जनो भवति सुजनस्तु कनकघटवत् दुर्भेद्यश्चाशु संयः। अर्थात यह दुर्जनः भवति सः मृत्तिका घटः इव भवति। यथा मृत्तिका घटस्य विनाशः भेदः अतीव सुकरः भवति तथैव दुर्जनस्यापि।
दुर्जनस्य विनाशः अतीव सुकरः। विनष्टे च सति तस्मिन् दुर्जने सामर्थ्यं नास्ति यत् सः पूर्ववत् आत्मस्थितिं प्राप्नुयात्, किन्तु सुजनः तथा नास्ति। सज्जनः कनकघटवत् भवति। यथा सुवर्णस्य घटस्य विनाशः अतीव दुष्करः भवति, विनश्यते चेत् तदापि पूर्ववत् आत्मस्थितिं प्राप्तुं सः सर्वथैव समर्थः, तथैव सज्जनोऽपि भवति इति आशयः अस्य। स किं सखा साधु न शास्ति योऽधिपम्, हितान्नयः संशृणुते स किं प्रभुः, सदानुकूलेषु हि कुर्वते रतिम्, नृपेष्वमात्येषु च सर्वसम्पदः। अर्थात यह अमात्यः भृत्यः स्वामिनं हितवचनं न शास्ति, सः अतीव निकृष्टः निन्दनीयः भृत्यः भवति। एवमेव यः राजा हितोपदेष्टुः भृत्यात् सकाशात् हितवचनं न शृणोति, स राजापि कुत्सितः भवति। अतः सेवकेन हितवचनं वक्तव्यं, राज्ञा च ध्यानेन श्रोतव्यं। यतः परस्परानुरागवतोः परम्परानुरक्तयोः अनुकूलयोः एव राजभृत्ययोः सकलसम्पत्तयः विलसन्ति इति पद्याशयः। सिद्ध्यन्ति कर्मसु महत्स्वपि यन्नियोज्याः, सम्भावना गुणमवेहि तमीश्वराणाम्, किं वा भविष्यदरुणः तमसो निहन्ता, तं चेत् सहस्रकिरणो धुरिनाकरिष्यत्। अर्थात निकृष्टापि भृत्याः यत् महत्सु कार्येषु सफलाः लब्धार्थाः भवन्ति, तत्र न तेषां किञ्चित् महात्म्यम्, अपितु तेषां स्वामिनां गुरूणां प्रभवानां राज्ञाम् एव अयं महिमा। यथा हि रात्रिमनन्तरम् अरुणः स्वारुणिमां सर्वत्र प्रसारयति, तमो निहन्ति, तत्र अरुणस्य महिमा नास्ति, अपितु भानुः एव अयं महिमा। यतः रात्रिमनु यदि भानुः उदयन् इति स्वरथस्य धुरि अरुणं न आकर्ष्यत् चेत् तर्हि अरुणोऽपि तमो निहन्तुं नैव प्राभविष्यत्। अतः यत् भृत्याः सफलाः भवन्ति, तत्र तेषां गुरूणाम् एव महिमा, तेषां गुरूणाम् एव महात्म्यं भवति इति पद्याशयः। धन्यवादाः। सुष्ठु प्रतिपादितम्। एवं महोदयस्य अस्य श्लोकवाचने यद् माधुर्यम् आसीत्, तथा श्लोकस्य संस्कृतेन एव प्रतिपादने यत् धाराप्रवाहत्वम् आसीत्, उभयमपि अस्माभिः श्लाघनीयं तथा अनुकार्यं वर्तते इत्युक्त्वा तेषां कृते साधुवादाः, तस्य कृते साधुवादाः। एवं अत्र उपस्थितासु या अन्तिमा वर्तते तां चिन्मयाम् अहम् अधुना अनुरुन्धे यत् सा श्लोकगायनेन अस्मान् तोषयतु। नमो नमः। श्रूयते वा? आं श्रूयते। अस्त्युत्तरस्यां दिशि देवतात्मा, हिमालयो नाम नगाधिराजः, पूर्वापरौ तोयनिधिवगाह्य, स्थितः पृथिव्या इव मानदण्डः। अर्थात भारत, जिसे देवभूमि कहते हैं, भारत की उत्तर दिशा में हिमालय नाम का सब पर्वतों में श्रेष्ठ एक देव पर्वत है। जैसे देव मनुष्य होके भी ईश्वर जैसा गुणवान, उदार, पुण्यशील होता है, वैसे ये पर्वत होके भी ईश्वर सदृश है। इसीलिए तो ये पर्वतराज नाम से प्रसिद्ध है। उसका विस्तार कितना है, क्या बताया जाए। पूर्व सागर से पश्चिम सागर तक ये फैला हुआ है। किनारे तक भी जाके ये रुका नहीं है, हाँ, पर
और अपर, ऐसे दोनों समुद्र में जाकर ये रुका है। जैसे कि पृथ्वी के मापन का ये एक भव्य दिव्य मानदंड ही है। जुगोत्पात्मानमत्रस्तो भेजे धर्ममनातुरः अगृघ्नुराधदे सोऽर्थ मसक्तः सुखमन्वभूत्। उस राजा दिलीप ने बिना डरे हुए अपने शरीर की रक्षा की, बिना रोगी होते हुए धर्म का सेवन किया, बिना लोभी होते हुए धन का ग्रहण किया और बिना आसक्त होते हुए सुख का अनुभव लिया। इसी के कारण राजा दिलीप सभी राजाओं का आदर्श माना जाता है। विवादे विषादे प्रमादे प्रवासे जले चानले पर्वते शत्रुमध्ये अरण्ये शरण्ये सदा मां प्रपाहि गतिस्त्वं त्वमेका भवानी। हे शरणागत वत्सले माते, पंडित के साथ वाद विवाद होते वक्त विषण्ण मतलब खिन्न अवस्था में मैं हूँ, तब भी मुझसे कुछ भूल हुई हो, तब भी मैं सफर में हूँ, तभी भी मैं जल और अग्नि के संकट में हूँ, तभी भी पर्वत में और अरण्य में संकट में फंसा हुआ हूँ, तभी भी और उस वक्त भी शत्रुओं ने मुझ पे कब्जा किया है, उस वक्त भी हे माते, हर समय हर पल तू ही मेरा रक्षण कर। तुझसे अलग मेरा कोई भी नहीं है। विरोधि सत्वोज्झित पूर्व मत्सरम द्रुमैरभीष्ट प्रसवार्चितातिथि नवोटजाभ्यंतर संभृतानलम तपोवनम तच्च बभूव पावनम। पार्वती के पवित्र आचरण का परिणाम सभोताल के परिसर में भी दिखाई दे रहा था। जो पशु पहले आपस में शत्रुत्व करते थे, वे सभी अभी अधिक प्रेम से मिलजुल कर रहने लगे थे। पेड़ सुंदर फलों से अतिथियों का सत्कार आदर सम्मान कर रहे थे। नई पर्णशालाएं निर्माण हुई थी। उस पर्णकुटी में से पवित्र अग्नि प्रज्वलित किए जाता था। उसी तरह पार्वती के पावन तप से संपूर्ण तपोवन ही बहुत पवित्र हुआ था। पार्वती की पवित्रता का दर्शन हमें इस श्लोक से किया गया है। न मोक्षस्याकांक्षा भव विभव वाञ्छापि च न मे न विज्ञानापेक्षा शशिमुखि सुखेच्छापि न पुनः अतस्त्वां संयाचे जननि जननं यातु मम वै मृडानि रुद्राणि शिव शिव भवानीति जपतः। अर्थात हे चंद्रमुखी माते, मुझे मोक्ष की इच्छा नहीं है, जग के वैभव की भी इच्छा नहीं है, मुझे विज्ञान की, शिल्प शास्त्र, कला, कौशल्य आदि की भी अपेक्षा नहीं है। तथापि मुझे आपसे कुछ मांगना है। मेरी यही एक इच्छा है कि मेरा पूरा जन्म मृडानी, रुद्राणी, शिव शिव, भवानी ऐसी उपासना से ही सम्मिलित हो जाए। शासनं पशुपतेः सकुमारः स्वीचकार शिरसा वनतेन सर्वथैव पितृभक्तिरतानां मेष एव परमः खलु धर्मः। कार्तिकेय ने भगवान शंकर जी की आज्ञा का सिर झुका के आदर भाव से स्वीकार किया। पितृभक्ति में तत्पर दृढ़ पुत्रों का पिता की आज्ञा का पालन करना, यही एक श्रेष्ठ धर्म है। धन्यवादः। किञ्चित् वक्तुमिह यद् इयं कोकिलायते इति प्रयोगस्य साधुत्यं किं कथमस्ति इति न जाने, तथापि अस्याः नाम गायने तथा सरलतया हिन्द्या प्रतिपादने तथा साधुत्वं माध्यमासीत् यत् एतादृश प्रयोगं कर्तुम् अहं प्रेरितः। यत् एषा
अधुना इतोपि द्वौ अस्माभिः आमन्त्रितौ, तथापि तौ न आगतौ कार्यान्तरवशात्। अतः अहं नाम चिन्मयां किञ्चित् प्रष्टुमिहे। चिन्मया, मैं आपसे कुछ पूछना चाहता हाँ हाँ। हूँ। कथं द्रष्टुं अनुभवति, अस्याः मूलं किम्? आपकी अ, संस्कृत में ऐसी अभिरुचि कैसे आई? इसका सोर्स एंड ऐसी अभिरुचि क्यों मैं आई? जब मतलब शाला में थी, पाठशाला में, संस्कृत पाठशाला में, तब मेरे गुरुजी, मेरे शिक्षक ने बहुत, मतलब वो संस्कृत बहुत अच्छी तरीके से पढ़ाते हैं। उन्होंने तब मुझे संस्कृत स्पर्धा की कुछ सूचना दी। तो मुझे अच्छा लगा कि मुझे पता नहीं था पहले कभी कि हाँ, संस्कृत की स्पर्धा भी ऐसे बहुत उच्च स्थान पर ली जाती है। तो मुझे एक मतलब मुझे पसंद आई ये कल्पना कि संस्कृत में भी मैं कुछ कर सकती हूँ। मतलब श्लोकों का पठन करना, कुछ स्तोत्र तो मैं बचपन से ही याद करती आई हूँ। तो मुझे अच्छा लगता है वो श्लोक एक लय में सादर करना, मुझे बहुत पसंद है। और इसी सब तरीके से मुझे बहुत सारे श्लोकों का अर्थ भी ज्ञात होता है। तो ये सब मुझे अच्छा लगा। जब मैं स्पर्धा में जाती थी तब वो संस्कृत का जो प्रसन्न और पवित्र वातावरण होता है वो मुझे बहुत पसंद है। और उसी तरह मतलब वहां से मुझे बहुत प्रेरणा मिलती है, भले यश मिले अथवा न मिले, बट मैं कुछ कर सकती हूँ संस्कृत में, यही बात मेरे मेरे लिए बहुत है। और मैं इसी तरह संस्कृत में बहुत कुछ सीखना चाहती हूँ, दूसरों को भी प्रेरणा देनी चाहती हूँ। धन्यवाद। आपसे और एक क्वेश्चन मेरा यही है कि इससे हाँ पहले हमारा एक क्वेश्चन था, उसमें हाँ भी बहुत लोगों ने कहा कि संस्कृत के श्लोक का वाचन जब करते हैं या मंत्र का वाचन, उससे एक हाँ अलग सा फीलिंग आता है जो किसी और भाषा के उच्चारण में नहीं आती है। वो लोग हाँ उसमें कह रहे थे कि वो तरंगित सा हो जाते हैं। आपका इस हाँ। पे कुछ विचार आप अपने हमारे साथ यहाँ शेयर करना चाहेंगे? सच्ची में ये बात बिल्कुल सच है, क्योंकि जब हम श्लोक श्लोक जब पढ़ते हैं तब उसका अर्थ तो हमें, जब हम लय में उसे अच्छी तरीके से पढ़ते हैं तब हमें याद, मतलब समझ जाता है कि हाँ, इस श्लोक में क्या कहा गया है। और इसी तरीके से हम जब अच्छी लय से वो श्लोक श्लोक का पठन करते हैं, तब एक मतलब अलग ही बहुत विश्वास आता है और बहुत अच्छा लगता है कि स्वयं स्फूर्ति आती है। तो मुझे श्लोक का मतलब मुझे तो ये बहुत पसंद है कि अलग अलग श्लोकों को अलग तरीके से उनका गायन करना, अलग तरीके से उनका सादरीकरण करना, ये मुझे बहुत पसंद है। और इसी की वजह से एक अलग भाव निर्माण होता है, तो मुझे ये पसंद है। अहम् अस्माकं नाम श्रोतारः ये भवन्ति तान् अहं किञ्चित् वक्तुमीहे यद् इयं हिन्द्या भाषते अधुना, तथापि संस्कृतेन भाषितुम् अपि इयं समर्था वर्तते। अधुना मम अन्तरीक्षाय मम प्रश्नः, भो अन्तरिक्ष, भवान् तबलावादनं करोति खलु? पाणिनिसूत्राणां पाठानन्तरं तबलावादने अभिरुचिः आगता वा, अथवा तबलावादनकारणात् पाणिनीय व्याकरणं पठितुम् इच्छा आगता इति वा? तयोः न कश्चन पाणिनिसूत्राणि तथा वर्तन्ते सूत्राणि तथा कानिचन वर्तन्ते खलु, यत् यदा पठ्यते आम्, यदा तथा पठ्यन्ते गतिः तानि तदा तबलावादनवत् कदाचित् अस्माभिः गतिः श्रूयेत। आयाति, श्रूयते। किन्तु तयोः न कश्चन सम्बन्धः मम विषये अस्ति। यतः बाल्यकालादेव अहं सङ्गीते रुचि मम अस्ति। तबलावादनमपि जानामि, गायनं मम मुख्यविषयः इति बाल्यकालादेव अस्ति। संस्कृतजगति मया प्रवेशः तु इदानीमेव विश्वविद्यालये कृतः, ततः पूर्वं न मया कदाचित् पठितमासीत्। आम्, अधुना तु संस्कृते नाम संस्कृतक्षेत्रे अधुना भवतः प्रायः वर्षत्रयं वा चतुष्टयं जातं। आम्, वर्षत्रयं आम्, जातम्।
अल्पीयसकालेनैव भवता तु शलाकपरीक्षायां स्वर्णपदकमपि प्राप्तम्, अतः अत्र प्रष्टुमीहे यत् संस्कृतस्य तथा सङ्गीतस्य एतयोः मध्ये कश्चन सम्बन्धः भवता अनुभूतो मया वा? सम्बन्धः दृष्टः। यदा सङ्गीतं जानामि करोमि तदा संस्कृते अपि किञ्चित् गास्यामि इति मया पूर्वकाले चिन्तितम् आसीत्, किन्तु संस्कृतेन पठनं तदा आसीत्, समयकालः गच्छति गच्छति इति यदा मया अवसरः लब्धः संस्कृतं पठितुं तदा अहम् अतीव मुदितः जातः, यतः संस्कृतसङ्गीतयोः यस्य ज्ञानम् अस्ति तस्य कृते महान् प्रमोदः भवति जीवने। एवम् अहम् एतत् मम अयं विश्वासः यत् यः सङ्गीतं संस्कृतं च जानाति सः एव सम्यक्तया संस्कृतस्य प्रचारप्रसारादिकं कर्तुं शक्नोति। विशेषतः बालेषु बालाः यथा वयं बहवः पाठयन्ति खलु संस्कृतम् एवं गायनेन, तान् बहु नाम बालाः इच्छन्ति। अग्रिमप्रश्नः हितेशाय। हितेश महोदय, किञ्चित् भवान् अधुना शृङ्गेरी परिसरे एव अस्ति किल? तथैव खलु ततः एव खलु अत्र आन्लैन् द्वारा अस्माभिः साकं भाषते भवान्? शृङ्गेरी परिसरस्य विषये किञ्चित् अस्मान् तस्य शृङ्गेरी परिसरस्य परिचयं किञ्चित् ददाति। शृङ्गेरी परिसरस्य परिचयं वा? नाम परिसरे भवता कथम् अनुभूयते अथवा परिसरस्य विषये भवता किञ्चित् वक्तव्यम् इति किमपि अस्ति चेत्? अत्र आदितः जगद्गुरूणां जगद्गुरु आदिशङ्कराचार्याणां मठमस्ति, अतः अत्र क्षेत्रमाहात्म्यं तु वर्तते एव, किन्तु ततोपि अधिकम् अत्र ये पाठयन्ति पठन्ति तेषामपि बहु वैशिष्ट्यं वर्तते। अत्र प्रायः सर्वेषु अपि प्रान्तेषु छात्राः आयान्ति पठित्वा। सर्वेभ्यः प्रान्तेभ्यः अहमपि तत्र कस्मिंश्चित् समये अहमपि तत्रैव आसम्। अहमपि तत्रत्य भूतपूर्वछात्रः। मम परिचयः नास्ति तथा पुनः ममापि नास्ति। अत्र सम्यक् अस्ति, वातावरणं बहु सम्यक् अस्ति, तुङ्गा नदी प्रवहति। कथम् अधुना? वृष्टिः इदानीं नास्ति, अस्मिन् वर्षे बहु न्यूना वर्तते। तथा भवतः भाग्यं वा दुर्भाग्यं वा इति न जाने, तथापि अस्माभिः तु तत्रत्य वृष्टिः अस्मभ्यं बहु रोचते। किन्तु इदानीं सम्यक् अस्ति, अत्र औष्ण्यं न अनुभूयते। सत्यं सम्यक्। तर्हि अत्र देहल्यां तु बहु औष्ण्यं वर्तते। वृष्टिः अस्ति तथापि औष्ण्यं तथैव वर्तते। अत्र एतदेव वैशिष्ट्यं, वृष्टिरस्ति वा नास्ति वा किन्तु औष्ण्यं तु नैव अनुभूयते। अनुष्ठानार्थं पठनं बहु सम्यक् अत्र वातावरणं भवति। अद्य पश्यन्तु, अत्र दक्षिणभारततः भवान् वर्तते, एवं अन्तरिक्षः उत्तरभारततः एवं मध्यभारततः चिन्मय अपि वर्तते। अन्तिमं नाम अहं चिन्तयामि अन्यौ यौ अवशिष्टौ तौ कदाचित् न अत्र नाम यातौ भवतः, अतः अहम् अन्तिमं किञ्चित् प्रष्टुमिच्छामि चिन्मयायै। चिन्मया, भवतीं प्रष्टुमिच्छामि, किञ्चित् संस्कृतेन वाक्यद्वयं वदतु, तेन वयं नाम कार्यक्रमस्य समाप्ति प्रति उद्युक्ताः भवामः। आप संस्कृत में 2 वाक्य बताइए, मतलब आप संस्कृत सीख रहे हैं एंड हमारा विश्वास है कि आप संस्कृत बोलते हैं। आप एतस्याः मातुः संस्कृत सम्भाषणं बहु सम्यक् वर्तते, अनया अपि अधुना संस्कृत सम्भाषणम् अधीयते। आम्, चिन्मय। अहं नमो नमः। मम नाम चिन्मया इनामदार इति। अहं छात्रा अस्मि। अहं पुण्यनगरे वसामि। मम संस्कृतभाषा मम संस्कृतभाषा मम प्रियभाषा अस्मि। अनेनैव ये संस्कृतं नाम भाषितुं
इच्छेयुः अग्रे, तेषां कृते अनेन बहु उत्साहः तेषां कदा वर्धते इति मम विश्वासः। एवं कार्यक्रमस्य समाप्तिः एव अधुना मया कर्तव्या वर्तते। तत्र आदौ ततः प्राक् मया यत् मुख्यं वर्तते, भवन्तः अस्मिन् समये नाम लाक्डौन् समये अपि अस्माभिः साकं संस्कृतप्रसाराय संस्कृतसप्ताह उत्सवस्य कार्यक्रमे अस्मिन् अस्माभिः साकं समवेताः, एवं तत्समवायेन अस्माकम् उत्साहं वर्धितवन्तः इति कृत्वा भवतां कृते सर्वेषां कृते सप्रणति धन्यवादाः। एवं यौ न आगतौ तयोः कृते अपि सप्रणति धन्यवादाः, यतोहि तयोः महान् उत्साहः, महती इच्छा आसीत् अत्र अस्माभिः साकं सम्मेलनं कृत्वा श्लोकवाचनादिकं कर्तुं, परन्तु कार्यान्तरवशात् एवम् अधुना समयः तथा वर्तते यत् यदा कदापि किमपि कुत्रचित् जायते, अतः तयोः न दोषः। एवं कार्यक्रमस्य अस्य समाप्तये अहं सर्वान् अनुरुन्धे यद् शान्तिमन्त्रपाठं मिलित्वा कुर्मः। आम्, चिन्मय भवती आरभता। आपकी शुरू की, हम आपके साथ जी वयं मिलित्वा शान्तिमन्त्रपाठं कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। धन्यवादः। ॐ शान्तिः शान्तिः शान्तिः। धन्यवादः पुनः भवद्भ्यः धन्यवादः। सर्वेभ्यः। नूनं पुनः कदाचित् यथा